does anybody want to chant 4-3 today? Vijaya Hetirajaga 1 to 55. Namaskar Guji. Okay. 1 to 55. Start. Okay, start. अथ पाणिनीय सूत्रपाठे चतुर्थाध्याये तृतीयः पादः युष्मदस्मदोरन्यतरस्यां कैश्च तस्मिन्ननि च युष्माकास्माकौ तव कममका वेकवचने अर्धात् यत् परावरधर्मोत्तम पूर्वाच दिक्पूर्वपदार्थैश्च ग्रामजनपदैकदेशादैन्यो मध्यान्मः असाम्प्रतिके द्विपादनु समुद्रं यञ् कालाटै श्राद्धे शरदः विभाषारोगा तपयोः निशाप्रदोषाभ्यां च श्वस्तस्तुच्छ सन्धिवेलाद्युरुतु नक्षत्रेभ्यो न प्रावृषयेन्यः वर्षाभ्यष्टक् छन्दसि टै वसन्ता च हेमान्ता च सर्वत्राञ्च तलोपश्च सायञ्चिरं प्राह्णे प्रगेव्ययेभ्यश्च युलौ तुच्छ विभाषा पूर्वाह्ना पराह्नाभ्यां तत्र जातः प्रावृषष्टप् संज्ञायां शरदो वै पूर्वाह्ना पराह्नार्द्र मूलप्रदोषा वस्करादौन् पतः पञ्च अमावास्याया वा अच सिन्वपकराभ्यां खन् अनङ्यौ च सर्विष्टा फल्गुन्यनुराधा स्वाति तिष्य पुनर्वसु हस्तविशाखाषाढा बह्ला लुक् स्थानान्तगोशालकरशाला च वत्सशाला बिजिदश्वयुक् क्षतभिषजो वां नक्षत्रेभ्यो बहुलं कृतलब्धक्रीतकुशलाः प्रायभवः उपजानुपकर्णोपनिवेष्टक सम्भूते गोषाढै कालात् साधु पुष्प्यत् पच्यमानेषु उक्ते च आश्वयुज्यावि ग्रीष्मवसन्तादन्यतरस्यां देयमृणे कलाप्यश्वत्तय वभुसाद् उन् ग्रीष्मावरसमाद् उय్ संवत्सराग्रहायनीभ्यां तैश्च प्रभवः दिगादिभ्यो यत् शरीरावयवाच। धन्यवादः। उत्तमं। वेंकटेश्वरन गोपाला. What? I will chant 1 to 40. युष्मदस्मदोरन्यतरस्यां कंच तस्मिन् अनिच युष्माकास्माकौ तव कममकावके वचने आर्दाद्यत् परावरादमोत्तमपूर्वाच्च दिक्पूर्वपदाट्टञ्च ग्रामजनपदैकदेशादण्टङौ मध्यान्मः असाम्प्रतिके द्विपादनुसमुद्रं यं कालाट्ठं श्राद्धे शरदः विभाषा रोगातपयोः निशाप्रदोषाभ्याञ्च श्वसस्तुच्च सन्धिवेलाद्युरुतु नक्षत्रेभ्यो न प्रावृषयेन्यः वर्षाभ्यष्टक् छन्दसि ठं
वसन्ताच्च हेमन्ताच्च सर्वात्राञ्च तलोपश्च गायं चिरं प्राण्ये प्रगेव्ययेभ्य प्रगेन्वेभ्यश्चुच्चुलौ तुच्च विभाषा पूर्वाण्हा पराण्हाभ्याम् तत्र जातः प्रावृष्ठप् संज्ञायां शरदो वि पूर्वाण्हा पराण्हार्द्रा मूलप्रदोषा वस्कराद्गुण पतः पन्तच अमावास्यायावा अच सिन्ध्वपकराभ्यां कन अणङौ च श्रविष्टा पल्गुन्यनुराधा स्वाति तिष्य पुनर्वसु हस्तविशाखाषाढा बहुलाल्लुक स्थानान्तगोशाल करशालाच्च वस्तशालाभिजिदश्व युक्षत विषजो वा नक्षत्रेभ्यो बहुलं कृतलब्धक्रीतकुशलाः प्रायभवः उपजानोपकर्णोपनिवेष्टक सम्भूते कोषाढ्यङ् कालात् साधु पुष्प्यत्पच्यमानेषु उक्ते च आश्वयुज्या वै ग्रीष्मवसन्तादन्यतरस्यां देये मृणे कलाप्यश्वत्थ यव भूसाद्गुण ग्रीष्मावरसमाद्वै संवत्सराग्राहयणीभ्याण्टञ्च व्याहरति मृगः तदस्य सोढं तत्र भवः दिगादिभ्यो यत् शरीराव yes sir धन्यवाद So 433, can you repeat the third sutra? 433. Venkateshwaran Gopala, can you repeat the third sutra? 433. yes sir tavaka mamaka vake sorry tavaka mamaka veka vachane. So this is Sukmo Lagati Pili. Tavaka Yes. mamaka veka vachane. Can you tell like that? Tavaka mamaka veka vachane. Can you repeat? तवक ममका वेक वचने तवक That's all. ममका वेक वचने न तव कम मक वेकवचने तव कम मक वेकवचने Why are you confusing Vijayaji? Tavaka mamaka veka vachane. Tavadeva. it is written in split mode that hyphen comes tavaka mamakau eka vachane va is becoming au a au e tavaka mamakau eka vachane that is tavaka mamakau eka vachane. That's all. Au becomes Svanta Desha. Yeah. Next, 34323. Yes sir. Can you repeat this? Yeah, I will repeat. सायञ्चिरं प्राण्ये प्रगेव्ययेभ्यश्चुच्चुलौ तुच्च शेश्चुच्चुलौ तुच्च पुनः वदतु सायञ्चिरं सायञ्चिरं प्राण्ये प्रगेव्ययेभ्य प्राण्हे प्राण्हे प्रगेव्ययेभ्यश्चुच्चुलौ तुच्च. Okay, correct. First. धन्यवाद. That's all. Everything else is okay. The rest I will tell tomorrow. Okay. महोदय सप्तमाध्याये द्वितीयपादे पञ्चमश्लोके उच्चारणस्य शङ्का इदानीं पृच्छामि वा श्वः वा? श्वः पृच्छतु. इदानीं वरुण आदित्यानन्दुरी भवान् चतुर्थ. आं महोदय वदामि.
अथ पाणिनीयसूत्रपाठे चतुर्थाध्याये तृतीयः पादः युष्मदस्मदोरन्यतरस्याङ्खं च तस्मिन्नणि च युष्माकास्माकौ तवकममकावेकवचने अर्धाद्यत् परावराधमोत्तमपूर्वाच्च दिक्पूर्वपदार्थं च ग्रामजनपदैकदेशादैण्ठयो मध्याह्नः असाम्प्रतिके द्वीपादनुसमुद्रय्यं कालाठ्ठञ् श्राद्धे शरदः विभाषारोगातपयोः निशाप्रदोषाभ्यां च प्रशस्तुच्च सन्धिवेलाद्रियतुनक्षत्रेभ्योऽड् प्रावृष एद्यः वर्षाभ्यष्टक छन्दसिठञ् वसन्ताच्च हेमन्ताच्च सर्वत्राञ्च तलोपश्च सायं चिरं प्राह्णे प्रकेव्ययेभ्यष्ट्युट्युलोत्युट् विभाषा पूर्वाह्नः पराह्नाभ्यां तत्र जातः प्रावृषष्ठप संज्ञायां शरदो भुञ् पूर्वाह्नः पराह्नार्द्र मूलप्रदोषापस्करात् भुञ् पथः पन्थ च अमावास्यायाव अच तावदेव महोदय। उत्तमं, धन्यवादाः। सुधा श्रीकांत, now you can ask your doubt. समय अस्ति वा महोदय? प्रायः पञ्चमश्लोके हकारानन्तरं मकार अस्ति। प्रायः मकारस्य उच्चारणम् आदौ भवति, अनन्तरं हकारस्य भवति खलु? ब्रह्मा कुत्र अस्ति? पञ्चमश्लोके सप्तमाध्याये द्वितीयपाद। अत्र पञ्चमश्लोक प्रायः हकारमकारयोः मध्ये यदा संयोगः भवति तदा मकारस्य उच्चारणम् आदौ भवति खलु, किन्तु अत्र हकारस्य उच्चारणम् आदौ कृतवान्, अतः शङ्का। तत्र किं भवति, एतद्विषये अहं किञ्चित् रिसर्च् कृत्वा वदामि। यदि आदिमवर्णः हकारः अस्ति चेत् तर्हि कथं वक्तव्यम् इति शङ्का आसीत्, तदर्थमेव अहम् एवम् उक्तवान्। இதுல வந்து யஹந்தி இஸ் பெட்டர் than ஹெமன், சோ ஸ்டார்டிங் அந்த ரூல் தெரியும். But for the Adima Varna, I have seen, let me confirm this tomorrow. If I am wrong, I will correct it. Audio la Pavan enna sollirkar Panchamam sir? Pavan enna sollirkar? Audio la. Myahanta. First M is told. M is told. Myahanta is easier to pronounce. Myahanta. இதோட அயச்சனா அந்த இதுதானங்க அவன்ட சொல்லணும். நீங்க ஜாலி போடுறத பத்தி எனக்கு எல்லாம் சொல்லிட்டு நாளைக்கு ப்ரோகிராம் இன்னைக்கு செய்து விடுவா. Easier to pronounceங்கிற ரீசன் கிடையாது. The reason is because when there is a anunasika varna conjoined with hakara followed by an anunasika varna, the anunasika varna is pronounced first. So that is the way Vedic pronunciation is there. That is why myahanta kshana is the correct pronunciation. That is the reason, not because it is convenient. One of the reasons can be a convenience factor. It is easier, etc. That is why Vedic people pronounce it. So I think Pancharadam sir is right and you are also right. Myahanta is what we have to pronounce. Mahoday, in this case alone, I mean, just out of curiosity, because this is more like a Dvandva Samasa, right?
Ha, ma, ya. So maybe that is why the ha should be pronounced separately first. That is the only reason why. See, why I got this doubt also is because when we were doing some work on this sutra, we were doing some work on this sutra. At that time, I have seen some scholars pronouncing ha first, the South Indian scholars. That's why I had this doubt, but I will clarify. I think Nagendra Pavan, if he has pronounced it as Nyanta, then it is correct. Sir, one I will thing check with I him once just more. want to tell. Rajaraman sir, 1 minute. This Ah. ma is part of ya. If you see that script, ma is not attached to ha. Is it so? I will confirm that tomorrow. Okay, namaste sir. येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ताः सुखिनो भवन्तु।